किं कुर्वत् सञ्जय कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलेषु मा ते सङ्गोऽस्त्व कर्मणि कर्मणैव संसिद्धिम् आस्थिता जनकादया लोकसंग्रहेवापि सम्पश्यन् कर्तुमर्हसि एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वोद्धरं कृतं ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति लिप्यते न स पापेन पद्मपत्रमिवाम्भसा आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं सा योगी परमो मता मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वं इदं प्रोतं सूत्रे मणिगणाय तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितमनो बुद्धिः मामे वैश्यं च संशयम् मया दक्षिण प्रकृति सूयते सच्चराचरं हेतुनानेन कौन्तेय जगत् विपरिवर्तते मैं ऋषा सप्तपूर्वे चत्वारो मनवस्तता मद्भावास मानसा जाता येषां लोके मा प्रजा दिवि सूर्यश्रेष्ठस्य नवेद युगपदुत्थिता यदि भासदृष्टि स्यात् भासस्तस्य महात्मना संनियम्य ग्रामं सर्वत्र समबुद्ध्य ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः वैनन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् विज्ञेयं दूरस्थं चान्तिके च तत् कर्मणा सुप्तस्य सात्विकं निर्मलं फलं तत्तु फलं दुःखम् अज्ञानं संसारफलम् श्रीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वर विद्वैतानि संयाति वायुर्गन्धानिवास्यात् दैवी सम्पन्मोक्षाय विबन्धायासुरिमता मा शुचा सम्पतं दैवीम् अभिजातोऽसि पाण्डव सद्भावे साधुभावे च साधत्य तत्प्रयुज्यते प्रशस्ते कर्मणि तथा चच्चक्ता पार्थयुज्यते यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविद्यो भूतिर्ध्रुवनीतिर्मतिर्मम गीता माता की जय गीता गुरुदेव की जय गीता गोपाल की जय सद्गुरुदेव महाराज की जय।